नमो नमः। सुप्रभातं। भवतां सर्वेषां स्वागतम्। अनुवर्तयामः अस्माकं पठनम्। अष्टाङ्गहृदये आदौ मङ्गलश्लोकेन आरम्भः। तत्र मङ्गलश्लोकः, अष्टाङ्गहृदये मङ्गलश्लोकः। रागादिरोगान् सततान् शक्तान् अशेषकायप्रसृतान् अशेषान् औत्सुक्यमोहारतिदां जगान यो पूर्ववैद्याय नमोऽस्तु तस्मै। ग्रन्थकारः वाग्भटः। ग्रन्थस्य नाम अष्टाङ्गहृदयं। यत्र आदौ अ, नमस्कारलक्षणं मङ्गलश्लोके। इदानीं अ, गतवर्गे वयं पठितवन्तः यत् ग्रन्थाः सन्ति, परम्परया आगतानि पुस्तकानि अपि एतानि। पुनः तत्रापि आम्, कस्मिन् काले एतानि इत्यपि वयं दृष्टवन्तः गतवर्गे। पुनः अ, अष्टाङ्गहृदयम् इत्युक्ते किम् इत्यपि वयं दृष्टवन्तः। उदाहरणम्, अष्टाङ्गहृदयम् इत्युक्ते अपि किम्, अष्ट अङ्गाः के इत्यपि वयं दृष्टवन्तः। पुनः किं कृतवन्तः वयं, तेषां तेषु ग्रन्थेषु अपि चरकसंहितायां, सुश्रुतसंहितायां, भेलसंहिता, काश्यपसंहिता एते सर्वे आसन्। अष्टाङ्गहृदयम् अष्टाङ्गसङ्ग्रहः इति अ, ग्रन्थद्वयं। तत्रापि अष्टाङ्गसङ्ग्रहः किञ्चित् विस्तारम्, अष्टाङ्गहृदयं नातिविस्तारं नातिसङ्क्षेपं, सारांशरूपेण सर्वं सङ्गृहीतं तत्र हृदयमिव सारमिव इति दृष्टवन्तः। तत्र एते सूत्रस्थानं, निदानस्थानम् इति विभागाः सन्ति। तेषु अपि सूत्रस्थानम् इत्युक्ते किं किं भवन्ति तत्रापि वयं दृष्टवन्तः। शरीरस्थाने किं भवति, निदानस्थाने किं भवति, एतत् सर्वं वयं पठितवन्तः गतवर्गे। इदानीं अ, वातः पित्तं कफः इति ज्ञानं सम्पादयितुं वयं चर्चाम् आरब्धवन्तः। तदेव इदानीम् अनुवर्तयामः। बृहत्त्रयी लघुत्रयी इति प्रसिद्धं अ, यस्मिन् ग्रन्थाः उल्लेखिताः। उदाहरणम् आकरग्रन्थाः इति चरकसंहिता, सुश्रुतसंहिता, अष्टाङ्गहृदयं। पुनः लघुत्रयी नाम माधवनिदान, शाङ्गधरसंहिता, भावप्रकाश इत्यपि प्रसिद्धाः लभ्यन्ते अपि इदानीं पुस्तकानि बहुत्र। तर्हि अ, मया टिप्पणीं लिखितम् अत्र। वस्तुतया श्लोकस्य संख्या अस्ति, अस्माकं पठनं सप्त अष्ट इति श्लोकस्य संख्या अस्ति। उदाहरणम् अत्र पश्यन्तु। वयम् अस्मिन् पुस्तके श्लोकसङ्ख्या अ, एतत्तु अष्टाङ्गहृदयमिति पञ्चमश्लोके वयं पठितवन्तः। इदानीं षष्ठे श्लोके किमस्ति, दोषाणाम् उल्लेखनमस्ति। वायुः पित्तं कफश्चेति त्रयो दोषाः समासतः विकृता विकृता देहं घ्नन्ति ते वर्तयन्ति च इति वयम् इदानीं पठन्तः आस्म। तदेव इदानीं अ, अत्रापि अन्यत् पुस्तकमपि अस्ति। अत्रापि वायुः पित्तं कफश्चेति त्रयो दोषाः समासतः विकृता अविकृताः देहं नन्ति ते वर्तयन्ति च ते व्यापिनोऽपि हृन्नाभ्योरधो मध्योर्ध्व संश्रयाः वयोः अहोरात्रिभुक्तानां ते अन्तमध्यादिगाः क्रमात् इति एतत् अद्य वयं पठामः। किञ्चित् पुनरावर्तनमपि भवति, अग्रे अपि सरामः तथैव। अस्तु, तदर्थमहं किञ्चित् अत्र लिखितवान्। आम्, इत्युक्ते टिप्पणीं लिखितवान् अहम् अत्र। वायुः लोके यथा अनिलः भवति, वायुः वाति लोके, पित्तम् इति यत्र यत्र उष्णं भवति लोके,
यत्र यत्र अनलः उष्णः अग्निः भवति लोके, पुनः लोके यत्र यत्र शीतलं भवति तत् चन्द्रेण संज्ञा भवति। उष्णः इत्युक्ते यत्र अग्निः वा सूर्यः वा संज्ञा भवति तत्र। अनिलः वातः वायुः तु भवन्तः जानन्ति एव। एवं लोके यथा लोकस्य अ, प्रभवमपि भवति, पुनः पालनमपि भवति लोके। यदा एते त्रयः सम साम्यरूपेण तिष्ठन्ति, तदा किं भवति, लोकस्य पालनमपि भवति। एकमपि तीक्ष्णं भवति चेत् लोके दोषः एव भवति किल लोके। इदानीं कथं साम्यं भवेत्, ग्रीष्मकाले अतीव उष्णं भवति चेदपि कष्टं, शैत्यकाले अतीव शैत्यं भवति चेदपि कष्टं, झञ्झावातः वा अथवा हरिकेन् टोर्नेडोस् इत्यादि भवति चेदपि वायुः अतीव झञ्झावाति चेत् अपि कष्टं। तथैव शरीरे अपि तथैव विज्ञापयितुम् एतानि पदानि उपयुक्तानि। वातः पित्तं कफः इति पदानि उपयुक्तानि। यथा वायुः पित्तं कफश्चेति त्रयो दोषाः समासतः। प्रथमतः दोषः इति किमर्थम् उक्तम् इति एकमस्ति। यतोहि शरीरं दूषयति इति कारणात् दोषः इति एकः। वातः किं दूषयति शरीरे इत्युक्ते शरीरं दूषयति वा इति प्रश्नः। पित्तं किं दूषयति, कफः किं दूषयति इत्युक्ते एते त्रयः किं दूषयन्ति इति प्रश्ने एते त्रयः शरीरं दूषयन्ति। शरीरं दूषयन्ति इति कारणात् एते त्रयः दोषाः इति कथ्यन्ते। यः दूषयति सः दोषः इति। पुनः यः दूषणहेतुः भवति स दोषः एव। शरीरस्य यदा रोगः भवति तदा एकस्य, वातः वा पित्तं वा कफः वा, तस्य अथवा उभयोः वा तीक्ष्णता वा अथवा वृद्धिः वा क्षयः वा इति यदा भवति, अतीव वृद्धिः वा अतीव क्षयः वा भवति चेत् तदा साम्यं यत्र भवति तत्र अरोगः भवति इति वयं दृष्टवन्तः। इति त्रयः एव अनेकविधाः दोषाः इव परिणमन्ति। यथा संसर्गसन्निपात दोषाः क्षयवृद्धि साम्यादिभिः भेदकारणैः बहुविधाः दोषाः सन्ति इति वयं दृष्टवन्तः गतवर्गे। इदानीं तत् किञ्चित् पुनरावर्तनं कुर्मः। अतः समासतः त्रयः एव इति वयं दृष्टवन्तः। उदाहरणम्, इदानीं सुश्रुतसंहितायां क्वचित् प्रथमाध्याये 41st श्लोकः वा 22 श्लोकः वा डिपेण्डिङ्ग् आन् द टेक्स्ट् बुक्, पञ्चमहाभूतशरीरसमवायः पुरुषः इति उच्यते इति आसीत्। तस्मिन् क्रिया सः अधिष्ठानं कस्मात् इत्युक्ते लोकस्य द्वैविध्यात्। लोको हि द्विविधः, स्थावरः जङ्गमः भवन्ति किल। तत्रापि पञ्चभूतानां पुरुषेण सह सम्बन्धः भवति। उदाहरणं, पृथिवी यथा आधारः भवति, शरीरम् अस्माकम् आधारः भवति किल। आकाशः अपि पञ्चभूत शरीरे अपि भवति, परन्तु पृथिवी वा आकाशः वा निष्क्रिया इति अत्र उक्तम् अस्मिन् ग्रन्थे। किं तत्र क्रियारूपम् अधिकं किं भवति चेत् सूर्यः, चन्द्रः, वायुः इत्युक्ते आपः तेजः वायुः, एते त्रयः पञ्चभूतेषु अतीव क्रियारूपं भवति। जगत् धारणमपि करोति क्रियारूपेण, जगत् पालनमपि करोति क्रियारूपेण इति वयं दृष्टवन्तः। तथैव शरीरधारणमपि शरीरपालनमपि कर्तुम् एते अतीव उपयोगाः एते, इत्युक्ते कफः वा पित्तं वा वातः वा। परन्तु तथापि
एतेषां नाम दोषः इति उक्तः। किमर्थं चेत् तत्र अधिकम् एकमपि भवति चेत् शरीरं दूषयति। न केवलं पालनं धारणं, दूषणमपि भवति इति कारणात् दोषः इति नाम एक संज्ञा अस्ति। किञ्चित् संज्ञा भवति। विसर्ग विसर्गा विसर्गात् विसर्गादान विसर्ग आदान विक्षेप, ये त्रयः एतत् क्रियारूपम्। अतः सोम इत्युक्ते चन्द्रः, सूर्य इत्युक्ते अग्निरूपम्, अग्निः सूर्यः, अनिलः वायुरूपं। यथा कुर्वन्ति क्रियारूपं विसर्ग आदान विक्षेपः, तथा धारयन्ति जगत् देहं कफ कफपित्त अनिलाः तथा इति चरकसंहिता पुनः उक्तं यावन्तः भावाः अस्मिन् लोके तावन्तः पुरुषे इति। यावन्तः पुरुषे तावन्तः लोके इत्युक्ते यूनिवर्स् इस् मैप्ड one on one mapping into body also इति। यावन्तः भावाः, अत्र टैप् अस्ति, भावाः इति लेखनीयम्। भावाः लोके तावन्तः पुरुषे, यावन्तः पुरुषे तावन्तः लोके इति बुधाः तु एनं द्रष्टुम् अभिसंह्रियन्ते इति एकमस्ति। पुनः सुश्रुतसंहितायामस्ति श्लेष्माणः एव देहसम्भवहेतवः। देहवर्धनं वा सम्भवं वा कारणं किं? क्रियारूपम् एतत्। कफपित्तं वातः इति क्रियारूपम् एतत् एव सम्भावयति देहमिति। देहोत्पादनं वा देहपालनं वा देहक्षयः वा अन्ते इति। यथा लोके अपि प्रलयं कदा भवति? यदा सूर्यः चन्द्रः वायुः आर्डर्लि भवति, परिणामपि एकम् आर्डर् भवति चेत् धारयति जगत्, अथवा डिसार्डर्लि भवति, अतीव चेञ्ज् इति तत्कमपि रूइण्ड् वा एतादृशं भवति चेत् तत्र सर्वं प्रलयहेतवः एव भवति किल। अतः तैः इत्युक्ते त्रिभिः व्यापन्न अव्यापन्नैः अधो मध्य ऊर्ध्व सन्निविष्टैः शरीरमिदं धार्यते अगारमिव स्थूणाभिः। अगारम् इत्युक्ते अपार्ट्मेण्ट् आर् हौस्, स्थूणाभिः इस् कालम्स् और बीम्स् सपोर्टिंग। अतश्च त्रिस्थूणम् आहुरेके, दिस् इस् आल्सो कॉल्ड एस् त्रिस्थूणम्। That also we studied last class. For example, the three pillars that it holds the body, especially kafaha in the hrut region, pitta between hrut and nabi, and then nabi region vataha pittam kafaha iti hrunnabi sthaha itukte between the two hrunnabiyoh madhye bhavati. That also we looked at last time. So अत्र व्यापन्नाः इत्युक्ते प्रलयहेतवः, अव्यापन्नः इत्युक्ते तत्र पिल्लर्स् इव धारयते इति, धार्यते इति एकमस्ति। तद् दृष्टवन्तः वयम्। मनुस्मृतवपि भूतानां प्राणिनः श्रेष्ठाः, प्राणिनामपि बुद्धिजीवनः, बुद्धिमत्सु अपि नराः श्रेष्ठाः इति उक्तम्। पुनः कफः इत्युक्ते जलम् इति अर्थः। का इत्युक्ते यत् जलेन वर्धते तत् कफः। कफः इत्युक्ते पर्यायः श्लेष्मा, श्लिष् आलिङ्गने इति क्रियाधातुरूपात् द्वयोः परमाणोः योजनं यत्र बैण्डिङ्ग् भवति तत्र श्लेष्मा कफः इति अस्माकं शरीरे। यत्र शीतलम् अपि कारणं भवति तदपि कफः इति उच्यते। पित्तम् इत्युक्ते तप सन्ताप, पित्तम् इति क्रियाधातुरूपात् शरीरे यत् यत् उष्णं भवति तत् पित्तम् इति संज्ञा भवति। तथैव वायुः अपि वा इति धातुरूपं क्रियाधातुरूपात् गतिगन्धनयोः इति क्रियाधातुरूपात् शरीरे यत् किमपि चलति अथवा यत् किमपि गतिं प्राप्नोति
इत्युक्ते यथा रक्तस्य प्रवाहं भवति किल सर्वत्र, पुनः प्राणाः अपि सञ्चरन्ति किल शरीरे। इत्युक्ते प्राणापान समान व्यान उदान इति पञ्चप्राणाः यथा गतिं प्राप्नुवन्ति शरीरे, तत् सर्वं वातः इति एव कारणं। धारयति, पोषयति, पालयति शरीरम् इति। पुनः एते एव एकम् अधिकं भवति चेत् तत्र शरीरदूषणकारणात् एते त्रयः एव वायुः पित्तं कफश्च इति दोषाः इति उक्ताः। किमर्थं चेत् रोगः यदा जायते तदा शरीरे दोषाः भवन्ति किल, अतः दोषाः इति कथयन्ति। आ, वायुं पित्तं कफं तथैव धातवः अपि उच्यन्ते। किमर्थं चेत् देहधारणात् शरीरस्वास्थ्यं यदा भवति तदा धातवः इति उच्यन्ते एते एव। मलाः अपि उच्यन्ते एते मलिनीकरोति इति कारणात्, तदपि वयं दृष्टवन्तः। इदानीं विकृताः अविकृताः देहं gnन्ति ते वर्तयन्ति च इति अग्रिमश्लोकः भवति। आम्, आदानम् आदानम् इत्युक्ते स- यथा मेघाः समुद्रात् जलम् आदाय, आदानम् इत्युक्ते स्वीकृत्य पुनः वायुना अन्यत्र गत्वा जलं विसृजन्ति, अ, तथैव रघुवंशे उक्तं यत् सज्जनाः अपि जलमुच्चिव इत्युक्ते मेघाः इव धनमपि क्वचित् स्वीकृत्य अन्यत्र ते दानं कुर्वन्ति इति अस्ति तत्रापि। विसर्गादानविक्षेपैः इति यथा भवति सोमसूर्य अनिलाः तथा, इत्युक्ते विसर्ग इत्युक्ते पुनः उत्सृजन्ति, आदानम् इत्युक्ते स्वीकुर्वन्ति इति। एवं विक्षेपः प्रायः यत्र वेगः दृश्यते तत्र विक्षेपणं भवति। धारयन्ति जगत् देहमिति। पुनः ग्रहाणां गतिः अपि, आयुधस्य गतिः अपि तत्र विक्षेपः इति अर्थः भवति। एवम् आदानं विसर्ग विक्षेपः इति कार्यरूपम्। विकृत अविकृताः, विकृताः इत्युक्ते किं? विकारं, माडिफिकेशन्स्। इत्युक्ते स्वभावप्रच्युताः। अविकृताः इत्युक्ते स्वभावस्थिताः, इत्युक्ते समः साम्यः, वेल् बेलेन्स्ड्, आल् त्री आर् वेल् बेलेन्स्ड्। वातः पित्तं कफः यदा स्वभावस्थिताः भवन्ति तदा, like if you go to kitchen or restroom, we operate, or even making the room correct temperature, correct fan, wind. What we do is we operate heat, cold, and fan, wind. So these three we operate in every environment we are in. So tathaiva, when they are in balance, then we are comfortable. In the same way, avikrutaha, swabhavasitaha shariram सम्यक् भवति, स्वास्थ्यं भवति, अरोगः भवति। यदा विकृताः भवन्ति मीन्स् फ्रम् द बैलेन्स् इफ् दे डिवियेट्, स्वभावप्रच्युताः, देन् दोषाः भवन्ति इति। एते त्रयः वायुः पित्तं कफश्च एति यदा विकारं न प्राप्नुवन्ति तदा शरीरं स्वास्थ्यं सम्पद्यते, संवृत्तं भवति। अविकृताः यदा एते त्रयः वायुः पित्तं कफश्चेति यदा विकारं प्राप्नुवन्ति एकैकशः व्यापिनः, शरीरे सम्पूर्णे व्याप्ताः एते, न हि वातं शिराः कश्चित् काश्चित्, न पित्तं केवलं तथा श्लेष्माणं, श्लीष्माणं वा वहन्ति एते अतः सर्ववहाः स्मृताः इति ग्रन्थेषु चरकसंहितायां सर्वशरीरचराः तु वातपित्तश्लेष्मणाः सर्वस्मिन् शरीरे कुपिता अकुपिता, इत्युक्ते क्वचित् अधिकाः क्वचित् न्यूनाः इति, शुभाशुभानि कुर्वन्ति इति अस्ति। एवं सर्वत्र तत् दत्तं ग्रन्थेषु अपि इति एकमस्ति। पुनः एकं श्लोकः अत्र वर्तते, तत् वायोः अहोरात् अहोरात्रिभुक्तानां ते अन्तमध्यादिगाः क्रमात् इति अग्रिमश्लोकं वयं पठामः। एकवारं कृपया भवन्तः अपि अनुवदन्तु।
वायोः रात्रि इति वदन्तु। वायोः रात्रि रात्रि भुक्तानां भुक्तानां तान् वायोः रात्रि भुक्तानां वायोः वायोः रात्रिभुक्तानां रात्रिभुक्तानां ते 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 अन्तमध्यादिगाः अन्तमध्यादिकाः क्रमात्। क्रमात् क्रमात् पुनः वदामि, वायोः रात्रिभुक्तानां वायोः रात्रिभुक्तानां रात्रिभुक्तानां ते अन्तमध्यादिगाः क्रमात्। ते ते अन्तमध्यादिगाः अन्तमध्यादिकाः क्रमात् क्रमात् अत्रापि दत्तं किल, इत्युक्ते वातः कुत्र अधिकतया प्रचुरता प्राप्नोति इत्युक्ते यदा वायोः अन्तिमदशे तदेकं, पुनः अहः इत्युक्ते दिनस्य अन्तिमदशे वातः अधिकतया प्रभवति। तथैव रात्रे अन्तिमदशः, भोजनसमये अपि, भोजन तत्पश्चात् पच्यमान मध्यावस्था अथवा जीर्ण जीर्ण अनन्तरं, भोजनस्य जीर्ण अनन्तरं तत् अन्तिम अवस्था। एवम् अत्र मया किञ्चित् टिप्पणीं लिखितमस्ति। इतोपि अवगन्तुम्, इत्युक्ते वातः पित्तं कफः इति त्रयाणां ज्ञानम् अधिकं प्राप्तुम् अत्र टिप्पणीः लिखिता मया। तत् कृपया एकवारं पश्यन्तु। वृद्धावस्थायां वातः अधिकतया भवति। कृपया अनुवदन्तु। वृद्धावस्थायां वातः अधिकतया भवति वदन्तु। वृद्धावस्थायां वातः अधिकतया भवन्ति भवति गोधूमकाले वातः अधिकतया भवति इति वदन्तु। गोधूमकाले वातः अधिकतया भवन्ति सायङ्काले यदा धेनवः पुनः गृहम् आगच्छन्ति, धूलिः उत्पादयति किल तत्र। अस्मिन् काले वाहनैः धूलिः उत्पादयति, दट् इस् कञ्जशन्, दट् इस् सायङ्काले, तदपि वातः भवति। पुनः रात्रि अन्तिमकाले नाम यदा यदा मध्यरात्रि अनन्तरं प्रातःकालात् पूर्वं, तत् अपि वदन्तु पश्चिमरात्रौ वातः प्रचुरतया भवति इति वदन्तु। पश्चिमरात्रौ वातः प्रचुरतया भवति भोजनस्य जीर्णानन्तरं वातः अधिकतया भवति इति वदन्तु। भोजनस्य भोजनस्य जीर्णानन्तरं वातः वातः अधिकतया भवति। एवम् अत्र वयोः रात्रिभुक्तानां ते अन्तमध्यादिगाः क्रमात् इति अस्ति। एवम् अत्र पश्यन्तु, कृपया अनुवदन्तु। युवा अवस्थायां पित्तम् अधिकतया भवति। युवावस्थायां पित्तम् अधिकतया भवति बाल्यावस्थायां कफः अधिकतया भवति। बाल्यावस्थायां कफः अधिकतया भवति अन्तमध्य आदि इति अत्र स्पष्टमस्ति किल, अत्रापि उल्लिखितं मया। इदानीं मध्याह्नकाले पित्तम् अधिकतया भवति इति वदन्ति। मध्याह्नकाले पित्तम् अधिकतया भवति प्रातःकाले कफः अधिकतया भवति। प्रातःकाले कफः अधिकतया भवति मध्यरात्रौ पित्तम् अधिकतया भवति। मध्यरात्रौ पित्तम् अधिकतया भवति भोजनस्य पच्यमानवस्थायां पित्तम् अधिकतया भवति। भोजनस्य पच्यमानवस्थायां पित्तम् अधिकतया भवति भोजनात् तत्पश्चात् कफः अधिकतया भवति। भोजनात् तत्पश्चात् कफः अधिकतया भवति भोजनस्य जीर्णानन्तरं वातः अधिकतया भवति। भोजनस्य जीर्णानन्तरं वातः अधिकतया भवति एवम् आदिमध्ये अन्तः वयः वा अहः इत्युक्ते दिनं, रात्रि अथवा भुक्तानाम् इत्युक्ते भोजनस्य जीर्ण अवस्था, आदिमध्य ते अन्तमध्यादिगाः क्रमात् इत्युक्ते वातः प्रथमं पित्तं द्वितीयं कफः इति अन्तमध्यादिगाः इति क्रमात् रेस्पेक्टिव्लि इति अस्ति। पुनः तत्रापि अग्रे अनुवदन्तु भवन्तः, स्पष्टं भविष्यति भवतां। कफस्य तामसिकं इति, तामसिकमपि कफस्य, पुनः सत्वमपि, उभयमपि गुणद्वयं भवति कफस्य। तथैव
तथैव कफस्य सात्विकमपि भवति तामसिकमपि भवति, गुणद्वयं भवति। पित्तस्य अपि सत्त्वं भवति रजः भवति, गुणद्वयं भवति। वायुः वातस्य तु केवलं रजस् एव गुणः भवति इत्यपि उक्तं ग्रन्थेषु। तदेव वयम् इदानीं पठामः। कफस्य सात्विकं कफस्य तामसिकं कुत्र दृश्यते? भोजनात् तत् इत्युक्ते कफस्य सात्विकम् अपि भवति, कफस्य सात्विकं तामसिकम् उभयमपि भवति। तत् कुत्र दृश्यते इत्युक्ते भोजनात् तत्पश्चात् तामसिकम् अनुभवति वा, निद्रा आयाति वा? आमाम् आम् अतः एव तामसिक गुण तत्र दृश्यते। कफस्य सात्विकं कुत्र दृश्यते? इदानीं दिने दिने किं भवति? प्रातःकाले आदिः भवति किल, दिनस्य आदिः भवति, तदा कफः एव भवति। तस्मिन् काले सत्वं कफस्य तत्र भवति। प्रातःकाले जनस्य प्रकृतिः कथं भवति? सामान्यतया सात्विकी भवति। तदानीं जूदं द्यूतं सुरापानम् इत्यादि भवन्ति वा? तदानीम् आपणाः अपि तादृशा अपि ददति किल, न भवन्ति किल तस्मिन् काले। परन्तु तानि एव रात्रिप्रारम्भे प्रभवन्ति। इत्युक्ते रात्रि आदिमकाले प्रारम्भकाले कफः तामसिकरूपं तत्र भवति। कफस्य तामसिककारणतः व्यसने प्रवृत्ताः भवन्ति जनाः। एवं कफस्य सात्विकमपि भवति तामसिकमपि भवति। कस्मिन् काले निद्रा स्वभावतः आगच्छति इति तस्मिन्नेव रात्रिप्रारम्भकाले एव निद्रा तामसिकरूपं भवति कफस्य इति एकम्। चरकसंहिता सूत्रस्थानम् अध्यायं 21st chapter, depending on the textbook, either it's 58 shloka or other, Ratri Swabhava Prabhava cha Nidra is also given there. Then Swapna Doshaha Kada Bhavati iti Ekaha इत्युक्ते रात्रि पश्चिमभागे इत्युक्ते तृतीयं रात्रि पश्चिमभागे इत्युक्ते कदा? प्रथमभागे तु एवं भवति, मध्यमभागे एवं भवति, परन्तु पश्चिमभागे यदा प्रातःकालपूर्वं मध्यरात्रि अनन्तरं तदा किं भवति? स्वप्नाः आगच्छन्ति। यतोहि रजस् अधिकं भवति, वातः कारणात् उत्थानसमयं यदा भवति तदा रात्रि पश्चिमभागे स्वप्नदोषाः कदा भवति इत्युक्ते रात्रि पश्चिमभागे भवति। वातस्य अधिकतया निद्रा सम्यक् न आयाति सामान्यतया। अर्धविकसित अवस्था कदा भवति? तदा एव स्वप्नाः भवन्ति। रात्रि पश्चिमभागे एव अर्धविकसित अवस्था भवति, तदा एव स्वप्नदोषः भवति, न वा? एवं गुणद्वितयम् अपि कफे ज्ञातव्यं किं? सत्त्वतमो बहुलाः आपः इति एकं प्रसिद्धं वाक्यमस्ति। सत्त्वतमो बहुलाः आपः। आपः शीतलं तदेव अस्ति। सत्त्वतमः बहुलाः आपः इति कारणात् एव एवं कफः अपि तथैव भवति। तथा पित्तस्य अपि सत्त्वप्रधानं भवति, परन्तु रजसः अपि सम्मिश्रणं मन्यते पित्तस्य, तथा मन्यते तथा। वातस्य तु रजसः एव प्रधानं भवति। यतोहि वातः प्रवर्तकः, प्रवर्तयति क्रिया, अतीव क्रिया रूपम्। यदा कफस्य मलिनता भवति तदा कफस्य किं गुणं प्रचुरम् अधिकं जायते? तामसिकं गुणम् अधिकं जायते। कफस्य मलिनता भवति। यदा दर्पणे धूलिः भवति चेत् यथादर्शो मलेन च इति अस्ति किल, आदर्शे मलिनं यथा धूलिः भवति, यदा कफस्य निर्मलता भवति तदा कफस्य सात्विकं प्रधानं भवति। यदा कफस्य मलिनता भवति तदा कफस्य तामसिकं प्रचुर भवति। यथा दर्पणे धूलिः भवति
तदनन्तरं धूलिनिवारणे किं भवति? दर्पणं निर्मलं भवति किल धूलिनिवारणे। तथैव भोजनात् पश्चात् यदा उदरपूर्णकाले कथं भवति? निद्रा तन्द्रा भवति। कथं? यथा दर्पणस्य आवरणे तमः इव। परन्तु भोजनस्य जीर्णानन्तरम् उदररिक्तं यदा भवति तस्मिन् काले कथं भवति? वास्तविकनिर्मलसात्विकरूपं विकसति तस्मिन् काले इति अधिकम्। इदानीं वातः पित्तं कफः इति अधिकं ज्ञानं कथं वयं प्राप्नुमः इति एवमस्ति। तैः इदानीम् अग्रिमश्लोकं पठामः, अष्टमश्लोकः एतत्। एतेन पठनेन अपि इतोपि अस्माकं त्रयाणाम् एतेषां ज्ञानम् अधिकं भवति अस्माकं। कृपया एतत् अनुवदन्तु। तत्र सम्बन्धः इत्युक्ते अग्निना सम्बन्धः। अग्निः इत्युक्ते पवर् आफ् डैजेशन्, जठराग्निः। सो जठराग्निः एण्ड् दोषः कथं सम्बन्धः इति दिस् नालेड्ज् विल् गिव् यू डैव् डीपर् फर् यू। कृपया अनुवदन्तु। तैः भवेत् तैः भवेत् विषमः विषमः तीक्ष्णः तीक्ष्णः मन्दः च मन्दः च अग्निः अग्निः समैः अग्निः समः। समैः समः। तैर्भवेद् विषमः तैर्भवेत् विषमः तीक्ष्णो मन्दश्च तीक्ष्णो तीक्ष्णो मन्दश्च मन्दश्च अग्निः समैः समः। अग्निः अग्निः समैः समैः समः। समः। एतस्य श्लोकस्य वयम् अर्थं ज्ञातुम् इदानीं चर्चां कुर्मः। तेन अस्माकं ज्ञानं सुष्ठु भवति। इत्युक्ते वातः पित्तं कफः एतेषां त्रयाणां ज्ञानं जठराग्नि सम्बन्धेन इतोपि सम्यक् भवति। इदानीं कृपया एवम् अत्र अस्ति, तैर्भवेद् विषमस्तीक्ष्णो मन्दश्चाग्निः समैः समः इति अष्टमश्लोकः। अहमत्र लिखितवान् किञ्चित्। एतत् किञ्चित् धैर्यं कृत्वा मम एव भाष्यम् इति टीकां रचितवान्। पश्यामः कथमस्ति इति। इदानीं चतुर्विधः अग्निः इति उक्तं सुश्रुतसंहितायां, पुनः अत्रापि उक्तं। इत्युक्ते चतुर्विधः कथम् इत्युक्ते एकं तु तीक्ष्णः, विषमः, प्रथमं विषमः, तीक्ष्णः इति द्वितीयं, मन्दः इति तृतीयं, पुनः समः इति चतुर्थम्। एवं चतुर्विधः अग्निः इत्युक्ते विषमः, तीक्ष्णः, मन्दः, समः इति अत्रापि मया लिखितं, टेबल् लिखितं, सो दट् इट् इस् क्लियर् टु यू। इदानीं जठराग्निः कथम् अग्निः भवति? चतुर्विधः कथम् इत्युक्ते प्रथमविधः विषमः, तीक्ष्णः द्वितीयः, मन्दः, समः इति चतुर्विधः अग्निः। परन्तु एते चतुर्विधः केन सम्बन्धेन इत्युक्ते केन दोषेण सम्बन्धेन भवति इत्युक्ते वातदोषसम्बन्धेन विषमः अग्निः भवति। जठराग्निः विषमः भवति इत्युक्ते समः न भवति। कदा समः भवति? when does the digestion take place in a orderly manner, in a normal manner? यदा आहारं वयं स्वीकुर्मः तदा आहारमपि काले अथवा सम्यक् यथाविधि, यथा काले, यथा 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 मात्रा इत्युक्ते कालमात्रादिविधि अनुसृत्य आहारसेवनात् प्रकृति अवस्थायां समः भवति अग्निः किल। यदा तत् सर्वं समः न भवति चेत् तदा किं भवति? समः इस् evenness, विषमः इस् odd, uneven. Even when we walk in the trail, समभूमि इत्युक्ते even flat surface. विषमभूमि इत्युक्ते uneven with all potholes and everything. So तथैव अत्रापि त्रिभिः दोषैः समैः दोषैः भवति चेत् समः भवति। परन्तु वातः यत्र प्रचुरता अधिकतया भवति शरीरे तत्र
कदाचित् डैजेशन् भवति, कदाचित् डैजेशन् न भवति। इत्युक्ते अप्स् एण्ड् डौन्स् भवति, समः न भवति, बेलेन्स्ड् न भवति। द द जीर्णं शरीरे तथा न भवति। अग्निः, जठराग्निः अपि तथा न भवति। परन्तु पित्तस्य अधिकं प्रचुरतया भवति चेत् तत्र तीक्ष्णः भवति अग्निः, जठराग्निः। तदा जीर्णं सर्वदा जीर्णं भवति। यत्किमपि खादति जनः सर्वदा जीर्णमेव भवति। केषाञ्चित् तत्र तीक्ष्णस्य विरुद्धं किम् अस्ति, मन्दः भवति। जीर्णस्य किञ्चित् तावत् अग्निः न भवति। कफप्रधानं यत्र भवति तत्र मन्दः भवति। एवं श्लोकस्य तात्पर्यमस्ति। परन्तु सुश्रुतसंहिता, चरकसंहिता इत्येषु ग्रन्थेषु भगवान् अग्निः, ईश्वरः अन्नस्य पाचकः। सौक्ष्म्यात् रसान् आददानः विवेक्तुं नैव शक्यते इति अस्ति। इत्युक्ते सूक्ष्मत्वात् न दृश्यते किं तत् अग्निरूपं। पुनः कथं ज्ञायते, कार्यैः एव ज्ञायते, उपलभ्यते। वैश्वानरः शरीरे रसान् आदाय मधुरादिरसान् गृहीत्वा परिपक्वं करोति किल जठरे उदरे, तस्य अग्नेः विवेचनं कर्तुं न शक्यते, अनलैस् वा द्रष्टुं वा न शक्यते। परन्तु वयं जानीमः प्राणः अपानः समानः इति त्रिभिः समायुक्तः वैश्वानरः किं करोति, अन्नं पचति। इत्युक्ते अग्निः, वैश्वानरः इत्युक्ते अग्निः, अन्नं पचति रसान् आदाय। भवन्तः जानन्ति एव, भगवद्गीतायामपि अस्ति, अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राण अपान समायुक्तः पचामि अन्नं चतुर्विधम् इति अपि अस्ति किल। वातः हि अग्निं प्रदीपयति, वातः एव पुनः अग्निं शमयति, निर्वापयति, क्षमयति किल। अतः वायुः स्वभावतः चञ्चलः, अस्थिरः किल। वायोः क्रियाः अपि चञ्चलाः भवन्ति, अत एव विषमः भवति। कदाचित् चञ्चलं, कदाचित् जीर्णं भवति, कदाचित् न भवति, चञ्चलं भवति, समः न भवति। चञ्चलत्वात् अस्थिरत्वात् एव विषमः भवति, न तु समः। इदानीं स्पष्टमस्ति किल। चञ्चलत्वात् एव, अस्थिरत्वात् एव विषमः भवति, न तु समः भवति, यत्र वायुः प्रचुरः भवति इति एकम्। इदानीं एतत् सर्वं सुश्रुतसंहिता, चरकसंहिता, एतत् सुश्रुतसंहिता अस्ति पुस्तकम्। अत्रापि इदानीं मम समीपे एतत् पुस्तकम् अत्रापि अस्ति, अत्र पश्यन्तु। एतदेव सुश्रुतसंहिता पुस्तकमस्ति एतत्। किं 292 पेज् दिस् इस्, I'll show you this book. Sushruta so this book, so I made some snippets of this and kept in my notes. For example, if you look at this, sorry, 292. So if you look at here, like Vishamaha, Vatena Tikshnaha, Pittena Mandaha, Shleshmana, Chaturtaha Samaha. This fourth one is Samaha. Vishamaha is first due to Vatena. Second is Tikshnaha due to Pitta. Then Mandaha is due to Shleshmana, and Kafayena is both are same. Kafa and Shleshma are Paryaya Pada. Sarva Samyat iti. तत्र यः यथा कालम् अन्नम् उपयुक्तं सम्यक् पचति सः समः समैः दोषैः. So I was using my notes based on these books only, like यथा कालम् अन्नम् उपयुक्तं, यथा कालं यथा मात्रं तत्सर्वं. So that discipline. Then विषमाग्निः कथं भवति, यः कदाचित् सम्यक् पचति, कदाचित् आत्मानशूलो, the Avarta, Tisar, Jatara, Gauravai, all these are like
descriptions that are given in, in Sushruta Samhita also, like Jataragni Bedaha, Prag Abhitah Agnihi Annasya Pachakaha Sa Chaturvidaha Bhavati, Doshan Abhipannaha Ekaha Vikriyam Apannaha Trividaha. Dosha Anabhipannaha Ekaha means when the doshas are not modified, Anabhipannaha, not Abhibhutaha means not attacked, then Ekaha, that is Samaha. Vikriyam Apannaha Trividaha. When modifications take place like Vata, Pittam, Kapha, then there are three kinds. So all these are in what I'm illustrating here is not only Ashtanga Hrudayam, Sushruta Samhita, Charaka Samhita, how these are described. And it's pretty fascinating how these are all, they're not difficult at all. If you go start reading Sushruta Samhita and Charaka Samhita because of your Samskritam Jnanam, they're all pretty easy like this. It is, but then nobody makes an effort to understand these concepts. They're very good fundamental concepts. So nobody takes time to. So all these are here. यह कदाचित् सम्यक् पचति कदाचित् न सम्यक् पचति तत् विषमाग्निः. यदा samah, when it is samah, when it is vishamah, all these are given here. The one we discussed just before. And also Tikshnagni katam bhavati. Yaha prabhutam api upayuktam annam. Eating heavily more, if somebody eats, ashu pachati. Pakante cha galatal vushto. So just want to give you these four kinds. That's all the goal is here. Vishamaha, Tikshnaha, Mandaha, and then very easy to understand also. The same book, the 47th shloka, let me show you this 47th shloka in this. So in the 47th shloka, what is given is Jhataro Bhagavan Agnihi Ishvaraha Annasya Pachakaha Sokshmat Rasan Dadadanaha Vivektum Naiva Shakyate Prana Apana Samanaistu Sarvataha Pavanaihi Tribihi Tikte Prana Apana Samana Dmayate Palyate Cha. So it goes Gatihi Bhavati. Dmayate is every Palyate Cha Sve Sve Sthane Vyavastitaihi. So thus it moves around the entire body. So just want to illustrate you, not just this Ashtanga Hrudayam that we are studying, all these are in. And then I also got some notes for you from Charaka Samhita also, how it is described there. In Vimanasthanam, this is Vimanasthanam as you have seen before. This Vimanasthanam is like remember we had these chapters, these sthanas, like Sutra Sthanam, Nidana Sthanam, Vimana Sthanam, Sharira Sthanam, Indriya Sthanam. These are divisions of the Grantha Vibhagaha. So Vimana Sthanam is third, and that in Charaka Samhita has how many chapters? 8 chapters, right? So in that, there is a 6th chapter, and the 12th shloka goes like this. Agnishutu Sharireshu Chaturvidaha Visheshaha Bala Anusarena Bedhena itukte Balanusarena Balam Anusrutya Bhavati Tadyatha Tikshnaha Mandaha Samaha Vishamascheti. See here also Chaturvidaha iti Agnihi. That also is given there. Then Tatra Tikshnaha Agnihi Sarva Apachara Sahaha. Apachara Rahitaha itukte Kim Kala, Matradi, like Parimanam, timeliness, quantity correctly in the food, Vidhi, Yatha Vidhi, appropriately. If you consume food like that, Ahara Sevanat, Prakruti Avasthayam, Avatishtate, Agni Samaha Bhavati. So various kinds of apacharaha, vividhan apacharan sahate tikshnagnihi, sarvan apacharan sahate tikshnagnihi.
That is why it is given as sarva apachara sahaha. Saha means sahate tikshnagnihi. Tad viparita lakshanastu mandaha. The opposite of this tikshnaha agnihi is mandaha agnihi. Samaha tu kalu apacharataha vikrutim apadyate. So samaha is when when there is no apachara, like that. And anapacharataha prakrutau avatishtate means that prakrutaha, without apachara, prakrutau is balance and normal. Samalakshananam, ipudu, all these samalakshanas, the opposite of that is called vishamaha. So the opposite of samaha is vishamaha is given in Charaka Samhita also. Iti ete chaturvidaha bhavanti agneyaha chaturvidhanam api eva purushanam. So now in Charaka Samhita, purushaha also there are 4 kinds, he says, based on these agni balam. Tatra vatalaha itukte, the people who are vata prakriti adhikaha. Vatalaha itukte vatalaha vatala, pumlinga vatalaha, silinga vatala. That kind of people, vatalanam jananam, tu katham bhavati vata abhibhuta bhavati, means vata will be too much. Agni adhishtane vishamaha bhavanti agneyaha. Ityukte kadachit jirnam kadachit na jirnam. Pittalanam katham bhavati pitta vibhutehi agni adhishtane tikshnaha bhavanti agneyaha. Shleshmanam tu shleshma vibhutaha kapha vibhutaha agni adhishtane mandaha bhavanti agneyaha. So all these are written in Shrishti Samhita and then Charaka Samhita and Ashtanga Hrudayam. I just want to compile all this and then share with you. Chaturvidaha agneyaha bala anusarena apachara rahitaha nama kala matradi vidhi anusritya ahara sevanat prakruti avasthayam avatishtate agnihi samaha. Yada agnihi samaha iva avatishtate अपचार रहितः नाम आहार सेवनं विषम वा विरुद्ध वा गुरुः वा आहार सेवनं भवति तदा यदा विविधान् अपचारान् सर्वान् अपचारान् तीक्ष्णाग्निः सहते तद् सर्वापचारसहः इति तीक्ष्णाग्निः एवमस्ति एवं पुनः तत्र अस्माकं सुश्रुतसंहिता मध्ये अपि एतत् सर्वं अग्रे बहु सरलमपि अस्ति एतत् सर्वं वयस्तु त्रिविधं बालं मध्यं वृत्तम् इति तत्र ऊन 16 वर्षाः बालः तेपि त्रिविधाः बालाः क्षीरपाः क्षीरन्नादाः अन्नादाः इति पुनः संवत्सरपराः क्षीरपाः द्विसंवत्सरपराः क्षीर अन्नदाः परतः तत्पश्चात् अन्नदाः इति बालाः अपि त्रिविधः. So just amazing fundamentals in all this Charaka Samhita and Shrishti. And since you studied Sanskritam, it is pretty easy for us to to study this. So we will continue studying this in the next class. Just wanted to get this. Let's do the any questions, any comments? So you can see here also in this. Vadatu Mahoday, Anant Mahoday. बहु सम्यक् अस्ति. Tadeva. Thank you, Mahoday. Then so we'll gain more understanding of Vata, Pittam, Kapha. That is the goal of our discussion. So again, how the nature, it is like this entire thing is described in a natural manner. The world around, Shastram should be like that. Jnanam, knowledge should also be like that. Anytime we study knowledge, it should always be related. So that is how this entire book is given. And then the fundamentals are given and their modifications are like, for example, why there are so many kinds of doshas, although the basic ones are 3. That's because
um, uh, because of the combination of combination of like, for Permutation example, combination. yeah, exactly, permutations combination. Like one dosha decreased and the other one is in balanced state or in a decreased state. One dosha is increased state, the other one is either decreased or balanced. This is or. Then it is called samsarga dosha. And then one dosha in balanced state and other one in decreased state, that is called still samsarga dosha. So one increased, other decreased or balanced. One dosha in the balanced, the other one increased. And then both doshas are in increased state, that also is samsarga dosha. And then both are in decreased state, that also is samsarga dosha. Both are moderately increased state, samsarga dosha. One dosha decreased, the other is increased state, that also is samsarga dosha. Therefore, there are 6 types of samsarga dosha. In Sannipata, Vruddhi Kshaya Karanat, Kopataha means one is increased, one is decreased. Vruddhi Kshaya, Kopataha means that prevalent means that vardhate iti. Then there are 10 types of sannipata combinations. One dosha is increased, other two moderately increased. Even in increase decrease, there is moderate, middle is moderate, and then decrease is less, and then increased is more. So like Tikshnataraha, Tikshnatamam, that also is there. Kshinatama, Kshinattamam, Kshinatara is there. So all these combinations will give Sannipata combination. So that's why, although these are Samsarga and Sannipata, there are many, many kinds of doshas possible. That's why this is Samasataha, like fundamental concepts were given. Like that is the brilliance of the authors, where you give the basic fundamentals 3 so that these combinations can be understood. Instead of confusing with many combinations, you build a shastram like that. So that's why these are. Anyway, so we'll do Mangala Shloka. Om Sarve Bhavantu Sukhinah Sarve Santu Niramayah Sarve Bhadrani Pashyantu Ma Kaschid Dukkha Bhag Bhavet. Om Shanti Shanti Shanti. So we'll continue in the next class. Namo Namaha. Dhanyavada. धन्यवादः महोदय। धन्यवादः। मुद्रणं कुत्र अस्ति महोदय? Mudranam? पूर्वतन वर्गस्य मुद्रणानि Oh, न कृतं. न कृतं। Yeah, that